ग्रामीणः टोपीनां विक्रयणार्थम् आपणं गच्छन्ति। मार्गमध्ये एकं वाहनमस्ति, सः वाहनेन चलति। शान्तः स विश्रयणार्थम् एकस्य वृक्षस्य अधः उपविशति, निद्रां करोति। वृक्षस्य उपरि बहवः वानराः सन्ति। टोपीः स्वीकृत्य वानराः गच्छन्ति। सः उत्तिष्ठति, पार्श्वे टोपीः न पश्यति। वानराणां शिरसे टोपीः पश्यति। सः एकम् उपायं चिन्तयति। ग्रामीणः स्वस्य टोपीः स्वीकृत्य वानराणाम् उपरि क्षिपति। वानराः तेषां टोपीः स्वीकृत्य ग्रामीणस्य उपरि क्षिपन्ति। ग्रामीणः भ्रमरः, वण्ड